अथ नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विमलमायतम् ददर्श भवनश्रेष्ठम् हनुमान् मारुतात्मजः। अर्धयोजनविस्तीर्णमायतम् योजनम् महत् भवनम् राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम्। मार्गमाणस्तु वैदेहीम् सीतामायतलोचना सर्वतः परिचक्राम हनूमानरिसूदनः। उत्तमम् राक्षसावासम् हनुमानवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम्। चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधम् रक्ष्यमाणमुदायुधैः। राक्षसीभिश्च पत्नीभिरावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम्। तन्नक्रमकराकीर्णम् तिमिङ्गिलझषाकुलम् वायुवेगसमाधूतम् पन्नगैरिव सागरम्। या हि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने सा रावणगृहे रम्या नित्यमेवानपायिनी। या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वारुद्धी रक्षो गृहेष्विह। तस्य हर्म्यस्य मध्यस्थवेश्म चान्यत् सुनिर्मितम् बहुनिर्यूहसंयुक्तम् ददर्श पवनात्मजः। ब्रह्मणोऽर्थे कृतम् दिव्यम् दिवि यद्विश्वकर्मणा विमानम् पुष्पकम् नाम सर्वरत्नविभूषितम्। परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः। ईहा मृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितम् स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दरसङ्काशैरुल्लिखद्भिरिवाम्बरम् कूटागारैः शुभागारैः सर्वतः समलङ्कृतम् ज्वलनार्कप्रतीकाशैः सुकृतम् विश्वकर्मणा हेमसोपानयुक्तम् च चारुप्रवरवेदिकम् जालवातायनैर्युक्तम् काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकम् विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम् चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमम् कूटागारैर्वराकारैर्विविधैः समलङ्कृतम् विमानम् पुष्पकम् दिव्यमारुरोह महाकपिः तत्रस्थः सर्वतो गन्धम् पानभक्ष्यान्नसम्भवम् दिव्यम् सम्मूर्च्छितम् जिघ्रन् रूपवन्तमिवानिलम् सगन्धस्तम् महासत्त्वम् बन्धुर्बन्धुमिवोत्तमम् इत एहीत्युवाचेव तत्र यत्र स रावणः ततस्ताम् प्रस्थितः शालाम् ददर्श महतीम् शिवाम् रावणस्य महाकान्ताम् कान्तामिव वरस्त्रियम् मणिसोपानविकृताम् हेमजालविराजिताम् स्फाटिकैरावृततलाम् दन्तान्तरितरूपिकाम् मुक्ता वज्रप्रवालैश्च रूप्यचामीकरैरपि विभूषिताम् मणिस्तम्भैः सुबहुस्तम्भभूषिताम् समैरऋजुभिरत्युच्चैः समन्तात्सु विभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवम् सम्प्रस्थितामिव महत्या कुथयास्तीर्णाम् पृथिवीलक्षणाङ्कया पृथिवीमिव विस्तीर्णाम् सराष्ट्रगृहशालिनीम् नादिताम् मत्तविहगैर्दिव्यगन्धाधिवासिताम् परार्घ्यास्तरणोपेताम् रक्षोऽधिपनिषेविताम् धूम्रामगुरुधूपेन विमलाम् हंसपाण्डुराम् पत्रपुष्पोपहारेण कल्माषीमिव सुप्रभाम् मनसो मोदजननीम् वर्णस्यापि प्रसाधिनीम् ताम् शोकनाशिनीम् दिव्याम् श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता
स्वर्गोऽयम् देवलोकोऽयमिन्द्रस्यापि पुरी भवेत् सिद्धिर्वेयम् परा हि स्यादित्यमन्यतमारुतिः प्रध्यायत इवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानाम् च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानाम् च प्रदीप्तेत्यभ्यमन्यत ततो पश्यत्कुथासीनम् नानावर्णाम्बरस्रजम् सहस्रम् वरनारीणाम् नानावेषविभूषितम् परिवृत्तेऽर्धरात्रे तु पाननिद्रावशङ्गतम् क्रीडित्वोपरतम् रात्रौ प्रसुप्तम् बलवत्तदा तत्प्रसुप्तम् विरुरुचे निःशब्दान्तरभूषितम् निःशब्दहंसभ्रमरम् यथा पद्मवनम् महत् तासाम् संवृतदाम् तानि मीलिताक्षीणि मारुतिः अपश्यत्पद्मगन्धीनि वदनानि सुयोषिता प्रबुद्धानीव पद्मानि तासाम् भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि नियतम् मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति वा मन्यतः श्रीमानुपपत्या महाकपिः मेनेहि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता शरदीव प्रसन्नाद्यौस्ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपतिः श्रीमांस्ताराभिरिव संवृतः याश्च्यवन्तेऽम्बरात्ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तम् महतीनाम् शुभार्चिषाम् प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तकचपीनस्रक्प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रोपहतचेतसः व्यावृत्ततिलकाः काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित् परमयोषितः मुक्ताहारवृताश्चान्याः काश्चित् प्रस्रस्तवाससः व्याविद्धरशनादामाः किशोर्य इव वाहिताः अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः फुल्लालता इव महावने चन्द्रांशुकिरणाभाश्च हाराः कासाञ्चिदुद्गताः हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् अपरासाम् च वैदूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासाम् चक्रवाका इवाभवन् हंसकारण्डवोपेताश्चक्रवाकोपशोभिताः आपगा इव तारेजुर्जघनैः पुलिनैरिव किङ्किणीजालसङ्काशास्ता हेम विपुलाम्बुजाः भावग्राहाय शस्तीराः सुप्ता नद्य इवा बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणाम् व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनाम् रुचिरप्रभाः नानावर्णसुवर्णानाम् वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषा मुखमारुतसङ्कम्पैर्मन्दम् मन्दम् च योषिता शर्करासवगन्धः स प्रकृत्यासुरभिः सुखः तासाम् वदननिःश्वासः सुषेवे रावणम् तदा रावणाननशङ्काश्च काश्चिद्रावणयोषितः मुखानि च सपत्नीनामुपाजिघ्रन् पुनः पुनः अत्यर्थम् सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनाम् प्रियमेवाचरंस्तदा बाहूनुपनिधायान्याः पारिहार्यविभूषितान् अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे
अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरा त्वङ्कमन्यस्यास्तस्याश्चाप्यपरा कुचौ ऊरुपार्श्वकटी पृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणाः सुमध्यमाः एकीकृतभुजाः सर्वाः सुषुपुस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमालाग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानाम् माधवे मासि फुल्लानाम् वायुसेवनात् अन्योन्यमालाग्रथितम् संसक्तकुसुमोच्चयम् प्रतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतम् स्त्रीवनम् रावणस्य तत् उचितेष्वपि सुव्यक्तम् न तासाम् योषिताम् तदा विवेकः शक्य आधातुम् भूषणाङ्गाम्बरस्रजा रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रेक्षन्तो निमिषा इव राजर्षिविप्रदैत्यानाम् गन्धर्वाणाम् च योषितः रक्षसाम् चाभवन् कन्यास्तस्य कामवशम् गताः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः न तत्र काश्चित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हाम् जनकात्मजाम् तु न चाकुलीना न च हीनरूपा न दक्षिणानानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा महाराक्षसराजभार्याः सुजातमस्येति हि साधुबुद्धेः पुनश्च सोचिन्तयदात्तरूपो ध्रुवम् विशिष्टा गुणतो हि सीता अथायमस्याम् कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 9मः सर्गः।